नूति नापदावत् नाम ओ नमः ॐ नमो भवाय च नमः ॐ रुद्राय च नमः ॐ नमः शर्वाय नमः ॐ पशुपदये च नमः ॐ नमो नीलग्रीवाय च जनमः ॐ च नमः ॐ नमःकबबर्दिने जनमः ॐ युप्तकेशाय जनमः ॐ नमस्राक्षाय जनमः ॐ शन्वने जनमः ॐ नमो गिरिशाय जनमः ॐ शिपिष्टाय जनमः ॐ नमो मेडुष्टमाय जनमः ॐषुम जनमः ओम नमो ओ ह्रस्वाय च नम ओं वामनाय च नम ओं नमो बृहते च नम ओं वर्षीयसे च नम ओं नमो वृद्धाय च नम ओं संवृद्धने च नम ओं नमो अग्रियाय च नम ओं प्रथमाय च नम

ओम नमो ज्येष्ठाय च नमः ओम कनिष्ठाय च नमः ओम नमो पूर्वजाय च नमः ओम अपराजय च नमः ओम नमो मध्यमाय च नमः ओम अपगलपाय च नमः ओम नमो जगन््याय च नमः ॐ बुद्धिन्याय च नमः ॐ नमः च नमः ॐ प्रतिसर्याय नमः ॐ नमो यां याय जनमः ॐ क्षेम्याय नमः ॐ नम उर्वर्याय नमः ॐ कल्याय च नमः ॐ नमः श्लोक्याय नमः ॐ अवसान्याय जनमः ॐ नमो वन्याय जनमः ॐ कक्ष्याय जनमः ॐ नमःश्रवाय जनमः ॐ प्रदिश्रवाय जनमः ॐ नमो आशुसेनाय जनमः ॐ आशुरताय जनमः ॐ नमः शूराय जनमः ॐ आवभिन्दते च नमः ॐ नमो वर्मिणे नमः ॐ वरोदिने नमः ॐ नमो च नमः ॐ कवचिने नमः ॐ च नमः ॐ श्रुतसेनाय च नमः ॐ नमो दुन्दुभ्याय च नमः

ओम आयुधिने च नमः ओम नमः स्वायुधाय च नमः ओम सुधन वने च नमः ओम नमः च नमः ओम पत्याय च नमः ओम नमः च नमः ओम नेप्याय च नमः ओम नमः च नमः ं सरस्याय नमः ॐ नमो नाद्याय नमः ॐ वैशन्दाय च नमः ॐ नमः कूप्याय नमः ॐ अवट्याय च नमः ॐ नमो वर्ष्याय नमः ॐ अवर्ष्याय च नमः ओम नमो मेघ्याय च नमः ओम विद्युद्याय च नमः ओम नमये द्रियाय च नमः ओम आदप्याय च नमः ओम नमो वात्याय च नमः ओम रेश्मियाय च नमः ओम नमो वास्तव्याय च नमः ॐ वास्तुपाय च नमः ॐ नमः सोमाय नमः ॐ रुद्राय च नमः ॐ नमस्ताम्राय नमः ॐ अरुणाय नमः ॐ नमः शङ्गाय नमः ॐ पशुपतये च नमः ॐ नम उग्राय नमः

नमस्ताराय नमः ॐ नमः शम्भवे च नमः ॐ मयोभवे च नमः ॐ नमः शकराय च नमः ॐ मयस्कराय च नमः ॐ नमः शिवाय जमः ॐ शिराय च नमः ॐ नमस्तीत्याय ज नमः ओम कुल्याय च नमः ओम नभार््याय च नमः ओम अवार््याय च नमः ओम नमप्रतरणाय च नमः ओम उत्तरणाय च नमः ओम नमआतार्याय च नमः ओम मालाध्याय च नमः नमषष्ट्याय जनमः ॐ पेण्ड्याय जनमः ॐ नमसिगत्याय जनमः ॐ प्रवाह्याय जनमः ॐ नमयिरिण्ड्याय जनमः ॐ प्रपत्याय जनमः ॐ नमक्किगुं शिलाय जनमः ॐ क्षयणाय जनमः ओम नम कपर्दिने च नम ओं भूलस्त च नम ओं नमो गोष्ठ्याय च नम ओं गृह्याय च नम ओं नमस्तल्प्याय च नम ओं गेह्याय च नम ओं नम च नम ओं गह्वरेष्ठाय च नम ॐ नमो च नमः ॐ निमेष्प्याय च नमः ॐ नमः च नमः ॐ रजस्याय च नमः ॐ च नमः ॐ हरित्याय च नमः ॐ नमो लोप्याय नमः ॐ उलप्याय च नमः ओम ऊर्व्याय च नम ओं सूर्म्याय च नम ओं ओम पर्ण्याय च नम ओं पर्णश्याय च नम ओं ओम अभिघ्नते च ओम आखिधते च आम नमो वो नमः ॐ किरिकेभ्यो नमः ॐ देवानागुंहृदयेभ्यो नमः ॐ नमो विक्षिणकेभ्यो नमः ॐ नमो विचिन्वत्केभ्यो नमः ॐमानिर्हतेभ्यो नमः नम आमी वत्केभ्यो नमः ॐ नम आमी वत्केभ्यो नमः ॐ नम आमी वत्केभ्यो नमः इति रुद्रनाम त्रिसदी नाम अर्चनां सम्पूर्णम्